శ్రీ గురుభ్యో నమః. రుద్రాభిషేకం చేసుకుని తరించాలన్న కోరిక ఉండేవారికి అతి సులభమైన ఉపాయం శతరుద్రీయ పారాయణం, శతరుద్రీయంతో అభిషేకం చేసుకోవడం. ఈ శతరుద్రీయం వేదమంత్రాల వలె స్వరయుక్తంగా చదవాలన్న నియమమే లేదు. ప్రతి వారు నిత్యము చదువుకోవచ్చు. ఇది వేదోక్త రుద్రాభిషేకం కంటే కూడా మహిమాన్వితమని భారతంలోనూ పురాణాల్లోనూ చెప్పబడింది. మొదట సంకల్పం చెప్పుకొని తర్వాత దీన్ని ఇష్టమైనన్ని సార్లు పఠించవచ్చు. ప్రతిసారి సంకల్పం చెప్పనవసరం లేదు. కావున వారు వీరు అని లేకుండా శ్రద్ధ ఉండే ప్రతి ఒక్కరూ జపించి శుభ ఫలితాలను పొందవచ్చు. కాకపోతే శౌచ నియమాలను పాటించాలి. అనగా శుచిగా స్నానం చేసి ఉతికిన వస్త్రాలను కట్టుకొని పూజ చేసుకోవడం. పూజలో భాగంగా పరమశివునికి ఈ శతరుద్రీయంతో అభిషేకం చేసుకోవడం లేదా కేవలం పారాయణగా అయినా సరే చేసుకుని అత్యుత్తమ శుభ ఫలితాలను పొందవచ్చు. శౌచం లేనప్పుడు అనగా అశౌచంలో ఉన్నప్పుడు మాత్రం చదవకూడదు. శతరుద్రీయం ధ్యానం. ఆపాతాళనభస్థలాంతభువన బ్రహ్మాండమా విస్ఫురత్ జ్యోతిస్ఫాటికలింగమౌళి విలసత్ పూర్ణేందు వాంతామృతైః అస్తోకాప్లుతమేకమీశమనిశం రుద్రానువాకాంజపన్ ధ్యాయే దీప్సిత సిద్ధయే ధ్రువపదం విప్రోభిషించేచ్చివం. బ్రహ్మాండ వ్యాప్త దేహాభసిత హిమరుచాభాసమానా భుజంగైః కంఠే కాలాః కపర్దాః కలిత శశికలాశ్చండకోదండహస్తాః త్రక్షా రుద్రాక్షమాలా సులలిత వపుషస్యాంభవామూర్తిభేదాః రుద్రాస్త్రీ రుద్రసూక్త ప్రకటిత విభవానః ప్రయచ్చంతు సౌఖ్యం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజ్యం బ్రహ్మణాం బ్రహ్మణస్వత ఆనశృణ్వన్నోతిభిः సీదసాదనం. ఓం శ్రీ మహాగణాధిపతయే నమః. వ్యాస ఉవాచ ప్రజాపతీనాం ప్రథమం తేజసాం పురుషం ప్రభుం భువనం భూర్భువం దేవం సర్వలోకేశ్వరం ప్రభుం ఈశానాం వరదం పార్థ దృష్టవానాసి శంకరం తం గచ్చ శరణం దేవం వరదం భువనేశ్వరం మహాదేవం మహాత్మానం ఈశానం జటిలం శివం త్రక్షం మహాభుజం రుద్రం శిఖినం చీరవాసనం మహాదేవం హరం స్థాణం వరదం భువనేశ్వరం జగత్ప్రాధానమధికం జగత్ప్రీతమధీశ్వరం జగద్యోనిం జగద్వీపం జయతం జగతో గతిం విశ్వాత్మానం విశ్వసృజం విశ్వమూర్తిం యశస్వినం విశ్వేశ్వరం విశ్వవరం కర్మాణామీశ్వరం ప్రభుం శంభుం స్వయంభుం భూతేశం భూతభవ్యభవోద్భవం యోగం యోగేశ్వరం సర్వం సర్వలోకేశ్వరేశ్వరం సర్వశ్రేష్ఠం జగత్శ్రేష్ఠం వరిష్టం పరమేష్ఠినం లోకత్రయ విధాతారమేకం లోకత్రయాశ్రయం సుదుర్జయం జగన్నాథం జన్మ మృత్యుజరాగతిం జ్ఞానాత్మానాం జ్ఞానగమ్యం జ్ఞానశ్రేష్ఠం సుదర్విదం దాతారం చైవ భక్తానాం ప్రసాదవిహితాన్ వరాన్ తస్య పారిషదా దివ్యా రూపైర్నానావిధైర్విభోః వామనాజటిలాముండా హ్రస్వగ్రీవమహోదరాः మహాకాయా మహోత్సాహో మహాకర్ణాస్తథా పరే ఆననైర్వికృతైః పాదైః పార్థవేషైశ్చ వైకృతైః ఈదృశైశ్చ మహాదేవः పూజ్యమానో మహేశ్వరः సశివస్తాత తేజస్వీ ప్రసాదాద్యాదితే గృతः తస్మిన్ ఘోరే సదా పార్థ సంగ్రామే రోమహర్షిణే ద్రౌణికర్ణకృపైర్గుప్తాం మహేశ్వాసైః ప్రహారిభిः కస్తాం సేనాం తదా పార్థ మనసాపి ప్రదర్శయేత్. ऋते देवान् महेश्वासात् बहुरूपान् महेश्वरात्। तातुमुत्सहते कस्मिन् तस्मिन्नग्रतः स्थिते न हि भूतं समन्तेन त्रिषु लोकेषु विद्यते। गन्धेनापि हि सङ्ग्रामे तस्य क्रुद्धस्य शत्रवः विसंज्ञाहतभूयिष्ठा वेपन्ति च पतन्ति च। तस्मै नमस्तु कुर्वन्तो देवास्तिष्ठन्ति वै दिवि। ये चान्ये मानवा लोके ये च स्वर्गजितो नराः। ये भक्ता वरदं देवं शिवं रुद्रमुमापतिम्। इह लोके सुखं प्राप्यते यान्ति परमां गतिम्। नमस्कुरुष्व कौन्तेय तस्मै शान्ताय वै सदा। रुद्राय सितिकण्ठाय कनिष्ठाय सुवर्चसे। कपर्दिने कराळाय हर्यक्षवरदाय च। याम्याय रक्तकेशाय सद्वृत्ते शङ्कराय च। काम्याय हरिनेत्राय स्थाणुवे पुरुषाय च। हरिकेशाय मुण्डाय कनिष्ठाय सुवर्चसे। भास्कराय सुतीर्थाय देवदेवाय रंहसे। बहुरूपाय प्रियाय प्रियवाससे। उष्णीषिणे सुवक्त्राय सहस्राक्षाय मेडुषे। गिरीशाय सुशान्ताय पतये चीरवाससे। हिरण्यबाहवे राजन्नुग्राय पतये दिशाम्। पर्जन्यपतये चैव भूतानां पतये नमः। वृक्षाणां पतये चैव गवां च पतये तथा। वृक्षैरावृतकायाय सेनान्ये मध्यमाय च। स्रुवहस्ताय देवाय धन्विने भार्गवाय च। बहुरूपाय विश्वस्य पतये मुञ्जवाससे। सहस्रशिरसे चैव सहस्रनयनाय च। सहस्रबाहवे चैव सहस्रचरणाय च। शरणं गच्छ कौन्तेय वरदं भुवनेश्वरम्। उमापतिः विरूपाक्षं दक्षयज्ञनिबर्हणम्। प्रजानां पतिमव्यग्रं भूतानां पतिमव्ययम्। कपर्दिनं वृषावर्तं वृषनाभं वृषध्वजम्। वृषदर्पं वृषपतिं वृषशृङ्गं वृषर्षभम्। वृषाङ्कं वृषभोदारं वृषभं वृषभेक्षणम्। वृषायुधं वृषशरं वृषभूतं महेश्वरम्। महोदरं महाकायं द्वीपिचर्मनिवासिनम्। लोकेशं वरदं मुण्डं ब्रह्मण्यं ब्राह्मणप्रियं। त्रिशूलपाणिं वरदं खड्गचर्मधरं शुभम्। पिनाकिनं खड्गधरं लोकानां पतिमीश्वरम्। प्रपद्ये शरणं देवं शरण्यं चीरवासनं। नमस्तस्मै सुरेशाय यस्य वैश्रवणः सखा। सुवाससे नमो नित्यं सुव्रताय सुधन्विने। धनुर्धराय देवाय प्रियधन्वाय धन्विने। धन्वन्तराय धनुषे धन्वाचार्याय ते नमः। उग्रायुधाय देवाय नमः सुरवराय च। नमोऽस्तु बहुरूपाय नमस्ते बहुधन्विने। नमोऽस्तु स्थाणवे नित्यं नमस्तस्मै सुधन्विने। नमोऽस्तु त्रिपुरघ्नाय भवघ्नाय च वै नमः। वनस्पतीनां पतये नराणां पतये नमः। मातॄणां पतये चैव गणानां पतये नमः। गवां च पतये नित्यं यज्ञानां पतये नमः। अपां च पतये नित्यं देवानां पतये नमः। पूष्णोदन्तविनाशाय त्रक्षाय वरदाय च। हराय नीलकण्ठाय स्वर्णकेशाय वै नमः। श्री शिवाष्टोत्तर शतनामावली। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणिने नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ सितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ सर्वमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवासने नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमदाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ अहिर्बुध्न्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरसवे नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पूषदन्तभिदे नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। इति श्रीशिवाष्टोत्तरशतनामावलिः। శ్రీ గురుభ్యో నమః. దశరథకృత శని స్తోత్రం. ధ్యాత్వా సరస్వతీం దేవీం గణనాథం వినాయకం రాజా దశరథ స్తోత్రం సౌరేరిదమదాకరోత్. దశరథ ఉవాచ. నమః కృష్ణాయ నీలాయ సితికంఠనిభాయ చ. नमो नीलमयूखाय नीलोत्पलनिभाय च। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयानक। नमः पुरुषगात्राय स्थूलरोमाय वै नमः। नमो नित्यं क्षुधार्ताय नित्यतप्ताय वै नमः। नमः कालाग्निरूपाय कृतान्तक नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कराळिने। नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदायका। अधोदृष्टे नमस्तुभ्यं वपुः श्याम नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंसाय नमो नमः। तपसा दग्धदेहाय नित्ययोगरताय च। नमस्ते ज्ञाननेत्राय काश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च पशुपक्षिसरीसृपाः त्वया विलोकिताः सौरे दैन्यमासु व्रजन्ति च। ब्रह्मा शक्रोऽयमश्चैव ऋषयः सप्ततारकाः राज्यभ्रष्टाश्च ते सर्वे तव दृष्ट्या विलोकिताः। देशानगरग्रामाश्च द्वीपाश्चैवाद्रयस्तथा रौद्र्यदृष्ट्या तु ये दृष्टाः क्षयं गच्छन्ति तत्क्षणात्। प्रसादं कुरु मे सौरे वरार्थेऽहं तवाश्रितः। सौरे क्षमस्वापराधं सर्वभूतहिताय च। इति दशरथकृत श्रीशनैश्चरस्तोत्रम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते।